ॐ गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः श्रीगुरुचरणारविन्दाभ्यां नमः श्रीसुब्रह्मण्यध्यानम् ॐ निकृष्णैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाय हि सहस्रयुग अग्निर्विभ्राट्टिवसनः वायुश्वेदसिगदृगः संवत्सरभिषोवर्णैः नित्यास्तेऽनुचरास्तव सब्रह्मण्यागम् सब्रह्मण्यागम् सब्रह्मण्याम् श्रीसुब्रह्मण्यस्वामिने नमः श्लोकगणम् ॐ कृष्णः करोति करोति कृष्णः कृष्णः करोति कल्याणम् कल्याणम् करोति कृष्णः कृष्णः करोति कल्याणम् करोति कल्याणम् कल्याणम् करोति करोति कल्याणम् कंस कंस कल्याणम् करोति करोति कल्याणम् कंस कल्याणम् कंस कंस कल्याणम् कल्याणम् कंस कुञ्जल कुञ्जल कंस कल्याणम् कल्याणम् कंस कुञ्जल कंस कुञ्जल कुञ्जल कंस कंस कुञ्जल केसरी केसरी कुञ्जल कंस कंस कुञ्जल केसरी कुञ्जल केसरी केसरी कुञ्जल कुञ्जल केसरी केसरीति केसरी कालन्दे चल चल कालन्दे कालन्दे चल कल्लोल कल्लोल चल कालन्दे कालन्दे चल कल्लोल चल कल्लोल कल्लोल चल चल कल्लोल कोलाहल कोलाहल कल्लोल चल चल कल्लोल कोलाहल కల్లాల కోలాహల కోలాహల కల్లాల కల్లాల కోలాహల కుతూహలి కుతూహలి కోలాహల కల్లాల కల్లాల కోలాహల కుతూహలి కోలాహల కుతూహలి కుతూహలి కోలాహల కోలాహల కుతూహలి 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 నక్షత్ర అష్టవాక్యాని अग्निर्नः पादुकृत्तिकाः नक्षत्रम् देवमिन्द्रियम् विदमासाम् विचक्षणम् हविराशम् जुहोदना यस्य भान्तिरस्मयो यस्य केतवः यस्येवा विश्वाभुवनानि सर्वाः स कृत्तिकाभिरपि संवसानः अग्निर्नो देवस्य विदे ददातु कृत्तिका नक्षत्रदेवतायै अग्नये नमः प्रजापते रोहिणी वेदुपत्नी विश्वरूपा बृहते चित्रभानः सा न यज्ञस्य सुविदे दधातु यथा जीवेम शरदस्य वीराः रोहिणे देव्युदगात् पुरस्ताद् विश्वारूपाणि प्रतिमोदमाना प्रजापतिकम् हविषा वर्धयन्ति प्रिया देवानामुपयातु यज्ञम् रोहिणी नक्षत्रदेवतायै प्रजापतये नमः स्वमो राजा मृगशीर्षे नागण् शिवन्नक्षत्रम् प्रियमस्य धाम आप्यायमानो बहुधा जनेषु नेतः प्रजायमाने दधातु यत्ते नक्षत्रम् मृगशीर्षमस्ति प्रियगम् राजम् प्रियतमम् प्रियाणाम् तस्मै ते सोमहविषा विधेम सन्नये यद्युपदे सञ्चतुष्पदे मृगशिरो नक्षत्रदेवतायै सोमाय नमः आर्द्रया रुद्रप्रसमानयेते श्रेष्ठो देवानाम् पतिरग्नियाना नक्षत्रमस्य हविषा विधेम मानप्रजागम्रेरषण्मादवीरान् हेते रुद्रस्य परिणावृणग्
ಪಂಚಪಾನಾದುರಿತಾನಿ ವಿಶ್ವಾ ಅಭಾಗಸಗಂ ಸನ್ನದತಾಪರಾಜಿಂ ಆರ್ದ್ರಾ ನಕ್ಷತ್ರದೇವತಾಯೈ ರುದ್ರಾಯ ನಮಃ ಪುನರ್ನಾ ದೇವ್ಯಜಿತಿ ಸ್ಪೃಣಾತ ಪುನರ್ವಸೋ ನ ಪುನರೇತಾಯ ಯಜ್ಞಾಂ ಪುನರ್ನಾ ದೇವ ಅಭಿಯಂತು ಸರ್ವೇ ಪುನಃ ಪುನರ್ವಾ ಹವಿಡಾಯ ಯಾಮಃ ದೇವಾನ ದೇವ್ಯಜಿತಿರನರ್ವಾ ವಿಶ್ವಸ್ಯ ಭದ್ರೇ ಜಗದ ಪ್ರತಿಷ್ಠಾ ಪುನರ್ವಸೋ ಹವಿಡಾ ವರ್ಧಯಂತೆ ಪ್ರಿಯಂ ದೇವಾನಾಮಪ್ಯೇದುಪಾಸಃ ಪುನರ್ವಸೋ ನಕ್ಷತ್ರದೇವತಾಯೈ ಅದಿತ್ಯೈ ನಮಃ ಬೃಹಸ್ಪತಿ ಪ್ರಥಮಂ ಜಾಯಮಾನಃ ನಿಶ್ಯನ್ನಕ್ಷತ್ರಮಭಿ ಸಂಬಭೂವ ಶ್ರೇಷ್ಠ ದೇವಾನಾಂ ಪ್ರಜನಾದು ಜಿಷ್ಣಃ ದ್ವಿಷಾ ನ ಸರ್ವಾ ಅಭಯಂ ನಾಸ್ತ ಕೃಷ್ಯ ಪುರಸ್ತಾದಿತಮದ್ಯತಾನಃ ಬೃಹಸ್ಪತಿರ್ನ ಪರಿಪಾದು ಪಶ್ಚಾತ್ ಬಾಧೇಧಾನ್ ದ್ವೇಷ ಅಭಯಂ ಕೃಣತಾನ್ ಸುವೇರ್ಯಸ್ಯ ಪತಯಸ್ಯಾಮ ಪಶ್ಯ ನಕ್ಷತ್ರದೇವತಾಯೈ ಬೃಹಸ್ಪತಯೇ ನಮಃ ಇದಗಂ ಸರ್ಪೇಭ್ಯಾ ಹವಿರಸ್ತು ಜುಷ್ಟಂ ಆಶ್ಲೇಷಾ ಜೇಷಾ ಮನಯಂತಿ ಚೇತಃ ಯೇ ಅಂತರಿಕ್ಷಂ ಪೃಥಿವೀಂ ಕ್ಷಯಂತೆ ತೇನ ಸರ್ಪಾ ಸೋಹಮಮಾಗಮಿಷ್ಟಾಃ ಯೇನೋ ಜನೇಶೋ ಯಸ್ಯಾಪಿ ಸರ್ಪಾಃ ಯೇ ದಿವಂ ದೇವೇ ಮನು ಸಂಚರಂತೆ ಯೇಷಾಮಾಶ್ಲೇಷಾ ನಯಂತಿ ಕಾಮಂ ತೇಭ್ಯಃ ಸರ್ಪೇಭ್ಯೋ ಮಧುಮಜ್ಜುಹೋ ಮೇ ಆಶ್ಲೇಷಾ ನಕ್ಷತ್ರದೇವತಾಯೈ ಸರ್ಪೇಭ್ಯೋ ನಮಃ ಉಪಹೋದಾ ಪಿತರೋ ಯೇ ಮಘಾಸ ಮನಾಜಮದಸ್ಸುಗುರಸ್ಸುಗೃತ್ಯಾಃ ತೇನೋ ನಕ್ಷತ್ರೇ ಹವಮಾಗಮಿಷ್ಟಾಃ ಸದಾಭಿರ್ಯಜ್ಞಂ ಪ್ರಯತಂಜುಷಂತಾಂ ಯೇ ಅಗ್ನಿದಗ್ಧಾ ಯೇನಗ್ನಿದಗ್ಧಾಃ ಯೇ ಮಲ್ಲೋಕಂ ಪಿತರಃ ಕ್ಷಯಂತೆ ಯಾಗಿಶ್ಚ ವಿದ್ಮಯಾಗಂ ವಚನ ಪ್ರವಿದ್ಮಾ ಮಖಾಸ ಯಜ್ಞಗಂ ಸುಕೃತಂಜುಷಂತಾಂ ಗಭಾ ನಕ್ಷತ್ರದೇವತಾಯೈ ಪಿತೃಭ್ಯೋ ನಮಃ ಗವಾಂ ಪದಿ ಫಲ್ಗುಣೇ ನಾಮ ಸಿತ್ವಾಂ ತದರ್ಯಮನ್ವರ್ಣ ವಿತ್ರಚಾರ ತಂದಾವಯಗಂ ಸಲಿತಾರಗಂ ಸನೇನಾಂ ಜೀವಾ ಜೀವಂತಮಪ ಸಂವಿಷೇಮ ಯೇನೇಮಾ ವಿಶ್ವಾ ಭವನಾನಿ ಸಂಚಿತಾ ಯಸ್ಯ ದೇವಾನ ಸಂಯಂತಿ ಚೇತಃ ಹರ್ಯಮಾನಾ ಜಾತರಸ್ತು ವಿಷ್ಪಾನ ಫಲ್ಗುಣೇ ನಾಮ ಶಭಾರಾರವೇದೆ ಪೂರ್ವಫಲ್ಗುಣೇ ನಕ್ಷತ್ರದೇವತಾಯೈ ಹರ್ಯಂ ನೇ ನಮಃ ಶ್ರೇಷ್ಠ ದೇವಾನಾಂ ಭಗವಾಭಗಾಸೇ ತತ್ತಾಭಿಧಫಲ್ಗುಣೇ ತಸ್ಯ ವಿತ್ತಾರ ಅಸ್ಮಭ್ಯಂ ಚತ್ತಮಜಲಗಂ ಸುವೇರ್ಯಂ ವಾಪದಸ್ಯ ಪತಿಪಸನ್ನ ದೇಹ ಭಗಃ ದಾತಾ ಭಗಯತ್ಪ್ರದಾತ ಭಗಾ ದೇವೇ ಫಲ್ಗುಣೇ ನಾವಿವೇಶ ಭಗಸ್ಯ ತ್ವಂ ವಸವಂಗಮೇವ ಯತ್ರ ದೇವೇ ಸದಮಾದಂ ವದೇವ ಉತ್ತರ ಫಲ್ಗುಣೇ ನಕ್ಷತ್ರ ದೇವತಾಯೈ ಭಗಾಯ ನಮಃ ಆಯಾತ ದೇವಸ್ಸ ಪಿತಾಪಯಾತ ಹಿರಣ್ಯಯೇನ ಸುಭೃತಾರಸೇನ ವರಣಹಸ್ತಕಂ ಸುಭಗಂ ವಿದ್ಮನಾಪಸಂ ಪ್ರಯಚ್ಛಂತಂ ಪಪರಿಂ ಪುಣ್ಯಮಚ್ಛ ಹಸ್ತ ಪ್ರಯಜ್ಜತ್ಮೃತಂ ವಸೀಯಃ ರಕ್ಷಿಣೇನ ಪ್ರತಿಗರ್ಭೇಮಯೇನ ಸಾಕಾರ ಭಕ್ತಿ ಸವಿತಾ ವಿಧೇಯ ಯಾನಹಸ್ತಾಯ ಪ್ರಸವಾದ ಯಜ್ಞಾಂ ಹಸ್ತನಕ್ಷತ್ರದೇವತಾಯೈ ಸವಿತ್ರೇ ನಮಃ ತ್ವಷ್ಟಾ ನಕ್ಷತ್ರಮಭ್ಯೇತಿ ಚಿತ್ರಾಂ ಸುಭಗಂ ಸಂಜಪತಿಗಂ ರಾಜಮಾನಾಂ ನಿವೇಶಯನ್ನಮೃತಾನ್ ಮರ್ತ್ಯಾದಿಶ್ಚ ರೂಪಾಣಿ ವಿಹಂಸನ್ ಭವನಾನಿ ವಿಶ್ವಾಃ ತನ್ನಸ್ತಷ್ಟಾ ತದು ಚಿತ್ರಾಪಿ ಜಡ್ಡಾ ತನ್ನಕ್ಷತ್ರಂ ಬೋರಿತಾಸ್ತಮಯ್ಯಂ ತನ್ನ ಪ್ರಜಾಂ ವೀರಪದೇಗಂ ಸುನಾದ ಗಾಭಿನ್ನ ಅಸ್ಯೇ ಸಮನಗ್ದು ಯಜ್ಞಾಂ ಚಿತ್ರಾನಕ್ಷತ್ರದೇವತಾಯೈ ದೋಷೇ ನಮಃ ಆಯುರ್ನಕ್ಷತ್ರಮಭ್ಯೇತಿ ನಿತ್ಯಾಃ ತಿತ್ಮಶೃಂಗಾ ವೃಷಭಾರಾರುಮಾನಃ ಸಮೇರಯನ್ ಭವನಾಮಾದರಿಶ್ವಾಃ ಅಪದ್ವೇಷಾಗಂ ಸುನದ ತಾಪರಾಜೇಃ ತನ್ನಾ ಭಾಯಸ್ತು ನಿತ್ಯಾಸುನಾದ ತನ್ನಕ್ಷತ್ರಂ ಬೋರಿತಾಸ್ತಮಯ್ಯಂ ತನ್ನಾ ದೇವಾಸ ಅನುಜಾನಂದಕಾಮಂ ಯಥಾತರೇ ಮಧುರಿತಾನಿ ವಿಶ್ವಾಃ ಸ್ವಾತಿ ನಕ್ಷತ್ರದೇವತಾಯೈ ವಾಯವೇ ನಮಃ ದೂರಮಸ್ಮಚ್ಛತ್ರ ವಾಯುಂತಿ ಭೀತಾಃ ಅದೇಂದ್ರಾಗ್ನೇ ಸುನತಾಂ ತದ್ವಿಶಾಖೇ ತನ್ನಾ ದೇವಾನುಮದಂ ದುಯಜ್ಞ ಪಶ್ಚಾತ್ ಪುರಸ್ತಾದಭಯನ್ನಾಸ್ತ ನಕ್ಷತ್ರ
पत्रे विशाखे श्रेष्ठामिन्द्राग्ने भवनस्य गोपौ रुचोरश्चद्रोरपबाधवानौ अभक्षुतन्नु दधावराजिम् विशाखानक्षत्रदेवते इन्द्राग्निभ्याम् नमः विद्यास्महव्येर्नमसोपसज्ज मित्रम् देवम् मित्रधेयन्नास्तु अनुराधानि हविजावर्धयन्तः सदञ्जीवेव शरदस्य वीराः चित्रम् नक्षत्रमुदगात्मनस्तात् अनुराधा सगितयद्वदन्ते तान्मित्रयेति पशुभिर्देवयानैः हिरण्यजेर्विदतेरन्तरिक्षे अनुराधा नक्षत्रदेवतायै मित्राय नमः इन्द्राः ज्येष्ठामनुनक्षत्रमेति यस्मिन् वृत्रम् वृत्रदार्ये ददार तस्मिन्वयमपृतम् दुहानाः सुरन्दरे मधुरजन्दुरिड्डम् पुरन्दराय वृषभाय धिष्णवे अशाटाय सहमानाय मेजुषे इन्द्राय ज्येष्ठामधुमद्युहाना पुरन्दनाय गजमानाय लोकाम् ज्येष्ठानक्षत्रदेवतायै इन्द्राय नमः मूलम् प्रजाम् वीरपदीम् विजेया पराचेदनिर्विपराजाभिर्नक्षत्रम् वसुभिः समग्धा अहर्भो याद्युजमानाय मह्यम् अहर्माद्यसुविदे ददातु मूलन्नक्षत्रविजयद्वदन्ते पराजेम् वाचानिर्विन्विदामे शिवम् प्रजाये शिवमस्तु मह्यम् मूलनक्षत्रदेवतायैम् प्रजापतये नमः या दिव्या आवप्रयसा सम्बभूवः या अन्तरिक्ष उदपार्थिवीर्याः या शामशाटा अनयन्ति कामम् तानापश्यग्रश्यानाभवन्त याश्च गोप्यायाश्च नाद्र्याः समद्र्याः याश्च मे हुन्देरुदप्रासदेर्याः या शामशाटामधुपक्षयन्ते तानापश्यग्रश्यानाभवन्त पूर्वाषाढानक्षत्रदेवतायै अभ्यो नमः तन्नाविश्वेवसन्वन्तु देवाः तदशाढाभिसंयन्तु यज्ञा तन्नक्षत्रम् व्रदताम् वसुभ्यः गजर्वक्तरगजमानाय कल्पता शुभ्रा कन्याय वलयस्य वेदतः कर्मगतः सुगता वीर्यावतेः विश्वाहम् देवानि हविषा वर्धयन्तेः अषाढाकामुपयान्तु यज्ञाम् ष्टदेवतायै विश्वेभ्यो देवेभ्यो नमः शृण्वन्ति शाणामृतस्य गोपा पुण्यामस्यामवशुनाभिवाचम् महे देवे विष्णुपत्ने मजोर्या प्रदेजे मेनागम् अभिदायजावः त्रेधा विष्णुर्गायो विचक्रमे महेन्द्रिवम् वृषभे मन्तरिक्षम् तज्ज्वाले निश्रवयुच्छमाना पुण्यज्ञश्लोकम् यजमानाय गृह्णति श्रवणनक्षत्रदेवतायै विष्णवे नमः देवावसवः सोम्यासः सदस्रो देवे रजराश्रविष्टाः ते यज्ञम् पान्तरजसत्परस्तान् संवत्सरेण भवदज्ञस्वस्ते यज्ञम् न पान्तवसवः पुरस्तान् दक्षिणताभियम् श्रविष्टाः पुण्यम् नक्षत्रमपि संविशाम मानाराजरगसकम् सागन् सृष्टा नक्षत्रदेवतायैव सभ्यो नमः क्षत्रस्य राजा वरुणाधिराजः नक्षत्राणाम् सदभिषग्वसिष्टः तौ देवेभ्य कृणुतो दीर्घमायुः सदगम् सहस्रावेणजानि दत्तः यज्ञम् नो राजा वरुणमुपयातो तन्नाविश्वे अपि संयन्तु देवाः तन्नानक्षत्रकम् सदभिषग्विषाणाम् दीर्घमाय प्रतिरद्वेभिजानि सदभिषन्नक्षत्रदेवतायै वरुणाय नमः अजयेकपादुतगात् पुरस्तात् विश्वभूताय प्रतिपादमानः तस्य देवाप्यसमयन्ति सर्वे वाट्टपदासा अमृतस्य गोपाः विभ्राजमानस्य विधानमुग्रः आन्तरिक्षपदिहरगन्द्याम् कथम् सार्यम् देवमजमेकपादम् प्राष्टपदासो अनयन्ति सर्वे पूर्वप्राष्टपदानक्षत्रदेवतायै अजायैकपादाय नमः अहिर्वत्रियः प्रसमानयेते श्रेष्ठा देवानामुतमानुषाणाम् सम्ब्राह्मणा स्वपाद्याः प्राष्टपदासा अभिरक्षन्ति सर्वे
चत्वारयेकमभियर्मदेवाः ते पुत्र्यम् परिणद्यग्रस्तुवन्तः अयकम् रक्षन्ति नमसा वसत्या उत्तरप्राट्टपदानग्रत्तदेवता ये अहिर्भुद्रियाय नमः पोषारेवत्यन्वे निबन्धापदेवस्य यमानि हव्या प्रियदाजिषाणा सुखे नाजा मे रूपयादायज्ञाम् क्षुद्राम् वसान् रक्षदरेवतेनः गावो न अस्माकम् मन्वेति पोषा अन्नकम् रक्षन्दाभृता विरोपान् पाचकम् सजतान्विजमानाय यज्ञान् रेवते रक्षत्रदेवतायै पोष्णे नमः तदस्य नामस्य यजोपयाता सुभङ्गमिड्डोऽस्य वेभिरश्वेः सन्नक्षत्रकम् भविडा यजन्त मत्वा संवृग्ध यजुषा सुमग् यो देवानाम् विडजोहव्यमाह यस्य चोतापदस्य गोपा राजा भगवान् विचट्टा लोकस्य राजा महतो महान् सुगण्डः पन्थामभयम् कृणोत यस्मिन् नक्षत्रे जमयति राजाः यस्मिन्नेनदेवाः तदस्य दुर्गम् भविडायिता वा अपमात्मानम् भरणे भवन्त अपभरणे नक्षत्रदेवतायै यमाय नमः पञ्चशान्ति ॐ सन्नामित्रस्यं वरुणः सन्ना भवद्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्न विष्णुरक्रमः नमः ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वमेव प्रत्यक्षम् ब्रह्म वदिष्यामि ऋतम् वदिष्यामि सत्यम् वदिष्यामि तन्मामवत् तद्वक्तारमवत् अवतु माम् अवतु वक्तारम् ॐ शान्तिश्शान्तिश्शान्तिः सन्नामित्रस्यं वरुणः सन्ना भवद्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्ना विष्णुरक्रमः नमः ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीद् तद्वक्तारमावीद् आवीर्माम् आवीद्वक्तारम् ॐ शान्तिश्शान्तिश्शान्तिः सहना भवत् सहना भुनक्त सह वीर्यङ्करवामहे तेजस्विनामधेतमस्त्वमा विद्विषामहे ॐ शान्तिश्शान्तिश्शान्तिः नमो वाचेयाच जिदायाच निदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नम ऋषभ्यो मन्त्रगर्भ्यो मन्त्रपतेभ्यो मामा मृडयो मन्त्रकृत मन्त्रपतयः परा दुर्माहमृडे मन्त्रकृत मन्त्रपतेम् पराताम् वैश्व देवे वाचमुद्याचकम् शिवामदस्ताम् दुष्टाम् देवेभ्यः शर्म वेद्यो शर्म पृथिवे शर्म विश्वमिदम् जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतम् वदिष्ये भुवनम् वदिष्ये तेजो वदिष्ये यशा वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यम् वदिष्ये तस्माहमिदमुपस्तरणमुपस्तरणमुपस्तरणम् मे प्रजायै पशूनाम् भोजादुपस्तरणमहम् प्रजायै पशूनाम् भोजासम् प्राणापानौ मृत्यार्मापानम् प्राणापानौ मामाहाजट्टम्
మధుమనిష్యే మధుజనిష్యే మధుమజ్యామి మధుమదిష్యామి మధుమదేందేవేభ్యో వాచముద్యాసుగంధశ్రోషేణ్యాహం మనుష్యేభ్యస్తమ్ మా దేవాహమంతు సోపాది పితరో నమదంత ఓం శాంతి శాంతి శాంతిః తచ్చయ్యోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దేవే స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యః గోర్ధం జిగాతు భేషజం షణ్ణాస్త్యుద్విపదే సంచతుష్పదే ఓం శాంతి శాంతి శాంతిః ఘోష శాంతి మాధరిష్వాసన్నస్తపదశార్యః అహాని సంభవందనస్వగం రాత్రి ప్రతిధీయతాం సమశానాం యచ్చతి సమాధిత్యముదేతునః శివానశ్చందమాభవ సుమృఢేగా సరస్వతీ మాధేవ్యామసందృశే ప్రదిష్టాయాస్మాయ్యభయందిష్మ ఆవాదవాహి వేషజం వివాదవాహి యద్రవః తగం హి విశ్వభేషజో దేవానాం దూదయీయసే దావివో వాదో వాద ఆసింధోరాపరావదః దక్షం మే అన్య ఆవాదు పరాన్యో వాదు యద్రవః యదతో వాదతే గృహే మృతస్య నిధిరిహితః తదా నా దేహి దేవసే తదా నా దేహి భేషజం తదా నా మహ ఆవహ వాత ఆవాతు భేషజం శంభోర్మయోభోర్నో హృదే ప్రణ ఆయోగం విదారిషతే ఇంద్రస్య గృహాసిదంధా ప్రపద్యే చ గుస్సాశ్వః సహయన్మే అస్తి తేన ప్రపద్యే భువ ప్రపద్యే శుభ ప్రపద్యే భోర్భువ శుభ ప్రపద్యే వాయం ప్రపద్యే నాత్రాం దేవతాం ప్రపద్యేష్మానమాథనం ప్రపద్యే ప్రజాపతే బ్రహ్మఘోషం బ్రహ్మ ప్రపద్య వాం ప్రపద్యే అంతరిక్షం మగుర్వంతరం బృహదగ్నయ పర్వదాశ్చయస్వస్తిమానసాని ప్రాణాపాన మృత్యోర్మాపానం ప్రాణాపానౌ మామాహాజిష్టం మయి మేధాం మయి ప్రజాం మయి అగ్నిస్తేజో దధాతు మయి మేధాం మయి ప్రజాం మయేంద్ర ఇంద్రియం దధాతు మయి మేధాం మయి ప్రజాం మయి శౌర్యోగ్రాజో దధాతు దుభిరక్తిభిః పరిపాదమస్మానరిష్టేభిరశ్వినా సౌభగేభిః తన్నా మిత్రో వరుణో మామహంతామతిథిస్సింధ ప్రతిమేభుతజ్యో కయానశ్చిత్ర ఆభవదూతే సదా వృధ సఖా కయా సజిష్ణయా వృతా తస్తా సద్యోమతానాం మగిం భిష్టామచ్చ ఛందసః దృఢాజిగారు దేవసో అభేదునః సఖీ నామ పితా చరుతృణా శతం భవాస్యోతిభిః వయస్సు పన్నాపసేదురింద్రం ప్రియమేధారిషయోనాథమానా అబద్ధ్వాన్మిహి బోధ్యచర్మ్యస్మాన్నిహయేవ బద్ధాన్ సన్నో దేవీరభిష్టయ ఆపభవందు భీతయే శయ్యోరభిశ్రవందునః ఈశానావార్యానాం క్షయంతేశ్చర్షణీనా అపయాజామి భేషజాం సుమిత్రాణ ఆపవోషధయః సంద్వధర్మిత్రా తస్మై భూయాసుర్యోస్మాన్ వేట్యయం జ భయం జుష్మః
आपोहिष्टामयोभुवस्तानभोर्जेदधातना महेर्णाय चक्षसे योगशिवदमानसस्तस्य भागय देहनः उषतेरिव मातरः तस्मा अरङ्गमामवायस्य क्षया यजिन्वथा आपो जनयता जनः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता सुजगं समयत अन्तरिक्षकं शान्तन्दद्वायिना शान्तं तन्मे शान्तकं सुजगं समयत द्यः शान्ता सादित्येन शान्ता सा मे शान्ता सुजगं समयत पृथिवी शान्तिरन्तरिक्षकं शान्तद्योः शान्तिरवान्तरदिशा शान्तिरग्निशान्तिरादित्यश्चान्तिश्चन्द्रभाशान्तिर्नक्षत्राणि शान्तिरापश्चान्तिरोषधयश्चान्तिर्वनस्पतयश्चान्त्यग्दशान्तिरदाशान्तिरश्वशान्तिपुरुषशान्तिब्रह्मशान्तिब्राह्मणशान्तिश्चान्तिरेव शान्तिश्चान्तिर्मे अस्तु शान्तिः शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये हस्रेश्चक्रेश्च धृतिश्च तप मेधा प्रदिष्टा श्रद्धा सत्यं धर्मश्चैतानि वा तिष्ठन्तमनात्तिष्ठन्तमागश्रेश्चक्रेश्च धृतिश्च तप मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषः पुराजुषाजुषा दोषधीनागं रसेना पर्जन्यश्चर्मेणादस्ताममृतागुम्बन तच्चक्षर्देवहितं पुरस्ताच्चक्रमुच्चरत् पश्येम शरदशतं जीवेम शरदशतं नन्दाम शरदशतं वादाम शरदशतं भवाम शरदशतकं शृणवाम शरदशतं बभ्रवाम शरदशतमजेतास्याम शरदशतं जाग्यसौर्यं दृशे यमदगान्महतोर्नवाद्दिभ्राजमानस्य ऋणस्य मध्यात् समावृषवरोहिताग्रसौर्यामि पश्यन्मनसा पुनातो ब्रह्मणश्चादन्नसि ब्रह्मण आने स्वा ब्रह्मण आवपनमसिदानि देयं पृथिवे ब्रह्मण महीधानि तलेन महदन्तरिक्षन्ति बन्धाधार पृथिवेगं सदेवाङ्गदहं वेदतदहं धारयानि मामद्वेदोधिविश्वसते मेधामनीषे मा विशदागं समेते भूतस्य भव्यस्य वरुध्यै सर्वमायुरजानि सर्वमायुरजानि आभिर्गेभिर्यजता नभो नमाप्यायय हरिवो वर्धमानः यदा स्तोद्रभ्यो महि गोत्रा हृजासि भोजट्टपाजो अथ ते स्याम ब्रह्म प्रावादिष्मतन्नामाहासीत् ॐ शान्तिश्शान्तिश्शान्तिः मृत्युसूक्तम् अपैतु मृत्युरमृतं न आगन्वैव स्वतो न अभयं गृणात पर्णं वनस्पतरिवाहिरश्रीयताजं रयः सजतान्नः स जीपतिः परं मृत्यो अनुपरे हि पन्थायस्ते स्वयितरादेवयानात् चक्षुष्मते जन्मते देहे ब्रवेभिमानप्रजागुं रेरिषो वातभीरान् वातं प्राणं मनसान्वालभामहे प्रजापतिया भुवनस्य गोपाः समा मृत्योस्त्रायतां वाक्यगुं मसाज्जीवा जगामसेमहे अमृत्रभो यादधयद्यमस्य बृहस्पते अभिजस्ते रमञ्जः प्रत्यौहतामश्विना मृत्युमस्माद्देवानामग्ने भिषजा सचिभिः हरिगुं हरन्तमनियन्ति देवा विश्वस्य जानं वृषभं मदीनाम्
ब्रह्मसरोपवनमेतपागादयनम्माविवधेर्विक्रमस्वाल्केरग्निमिन्धान बुभो लोको शने महाभय लोकयोरुद्वादिमृत्यन्तराम्यः मृत्यो मापधेर्मा मे बलं विगृह मा प्रवाशेः प्रजां मा मेरेरिष आयरग्नजग्नजं त्वा हविषा विदेम मान महान्तमुदमान अद्भगं मान भुक्षन्तमुदमान भुक्षितम् मान वदेत् पितरं मात मातरं प्रियामानस्तनु वो रुद्ररेलिगः मानस्तो केतनये मान आयुषि मानो गोषुमानो अश्वेषुरीरिषः वीरान्मान रुद्रभामिगोऽवधीर्हविक्वन्तो नमसा विधेम ते प्रजापतेन त्वचेतान्यन्या विश्वा जातानि भरिता बभूव यत्कामास्ते जुहुमस्तन्नास्तु वयज्ञस्यामपतयोरयीणाम् स्वस्तिदा विशस्पतिर्वृत्रः विमृध वशे ऋषेन्द्रः पुरयेतु न स्वस्तिदा अभयङ्करः त्र्यम्बकं यजामहे सुगन्धिम् वह्निवर्धनम् उर्वारुकमिव बन्धनाम् मृत्यार्मुक्तेयमामृतात् एते सहस्रमयुधम् पाशा मृत्योमत्याय हन्तवे त्वायज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा हरिगं हरन्तमनियन्ति देवाः विश्वज्येषानम् वृषभम् मदीनाम् ब्रह्मसरोपमनुभेदमागात् अयनम् मा विवधेर्विक्रमस्व मा च्युतो मृत्यो मा वधीः मा मे बलम् विगृह मा प्रमोषेः प्रजाम् मा मेरेरिषायुरुग्रा ऋचक्षसन्वा हविषा विधेम सर्जश्च गमानाय प्रवेमानाय मृत्यवे प्रास्मा आशा अशृण्वन् कामेनाजनयन् पुनः कामेन मे काम आगात् हृदयात् हृदयम् मृत्योः त्यजमेषा मदः प्रियाम् तदैतो भवामभि परम् मृत्यो अनुपरे हि पन्था यस्ते स्वयितरो देवयानात् चक्षुष्मते जन्मते दे ब्रवीमि मानः प्रजा गुम्रेरिषो वादवीरान् प्रपूर्यम् मनसा बन्धमानः नाधमाना वृषभम् च ऋषणीनाम् यः प्रजानामेकलाम् मानुषीणाम् मृत्युम् यदे प्रथमजामृतस्य सर्वेषु बाल्येषु लोकेषु मृत्यमान्तायत्ताः तेभ्यो यदाहुतेर्न जुहुयात् लोके लोकयेनम् मृत्युर्विन्देत् मृत्यवे स्वाहा मृत्यवे स्वाहेत्यपि पूर्वमाहुतेर्जुहोते लोकाल्लोका देव मृत्युमवयजते नैनम् लोके लोके मृत्युर्विन्दते यदमस्मे स्वाहामस्मे स्वाहे यजुक्वत्सञ्जक्षेदा अहम् मृत्युमवित्रम् कुर्वेदा मृत्यवे स्वाहेत्येकस्मादेवीयाञ्जुयात् एको वा अमस्मिल्लोके मृत्युः अशनया मृत्युरेव तमेवामस्मिल्लोके वयजते भ्रूणहत्याये स्वाहेत्यवभृत आहुदिञ्जुहोरे भ्रूणहत्यामेवावयजते तदाह यद्रोणहत्या पात्र्याथा तस्माद्यज्ञे विक्रियमयते
अमर्जर्वा अन्या ब्रोणहत्याया इत्याहुः द्रोणहत्या नाम मृत्युरिति यद्रोणहत्याये स्वाहेत्यवभृत आहुति जुहोति मृत्युमेवाहुत्वा तर्पयित्वा परिमाणम् कृत्वा द्रोणहत्येभेषजम् करोति एतादुम् हवे मण्डिपौ धन्यवः द्रोणहत्याये प्रायश्चित्तिम् विदाञ्चकार स्याभिप्रजायाम् ब्राह्मणगम् हन्ति सर्वस्मै तस्मै भेदजम् करोति जुम्पकाय स्वाहेत्यवभृतमुत्तमाहुतिम् जुहोति वरुणो वै जुम्पकः अन्तत एव वरुणमवयजते खलतेर्विक्लितस्य शुक्लस्य लिङ्गाग्रस्य भोक्तम् जुहोति एतद्वै वरुणस्य रूपम् रूपेणैव वरुणमवयजते मुञ्जामित्ता हविषा जीवनायतमज्ञादयक्ष्मादितराहादयक्ष्मात् ग्राहिर्यग्राहिर्यदे वेददे नन्दस्या इन्द्राग्ने प्रभामत्यमेन यदेक्षिताहुर्यदे वापरे दोयते मृत्योरम् जगन्नेदये वा तमाहारमिनिरृते रुपस्तारस्याहारिरवेणम् शतशारदाया सहस्राक्षेण शतशारदान शतायोषा हविषाहार्यमेणम् शतयजेवम् शरधोनयानेन्द्रो विश्वस्य दुरितस्य भारम् सदञ्जेव शरदो वर्धमानः शतम् हे मन्ताम् शतपसुन्दान् शतमिन्द्राग्ने स पिता बृहस्पतिः शतायोषा अभिषेकम् पुनर्गः आहारिषन्त्वापि सन्त्वा पुनराह पुनर्नवा सर्वाङ्ग सर्वम् तेजग्र सर्वमायच्च देवताम् तदेत्पदन्न विधिकेत विद्वान् यन्मृतः पुनरभ्येति जीवान् त्रिवृद्यद्भुवनस्यरसमृत् जीवगर्भानमृतस्य जीवान् नवग्रहमन्त्राः ॐ आसक्तेन रजसा वर्तमानानि भेषयन्नमृतम् मत्यञ्च हिरण्ययेन सवितारथेन देवो याजिभवनामि पश्यन् अग्निम् दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुकृतम् येषामेश पशुपतिः पशूनाम् चतुष्पदा कृतचद्विपदाः निष्क्रेतायम् यज्ञियम् भागमेतुरायस्पशायजमानस्य सन्तो अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः अग्निर्मार्थाधिपत्वकुत्पतिप्रसिव्या अयम् अपागम् रेतागम् सजिन्वते श्योना पृथिविभवानृक्षरा निवेशने यच्छानः सर्वसप्रधाः क्षेत्रस्य पदिना वयगम् हितेने वजयामसे रामः संवर्णयत्वा सुनामृणादीदृशे हरिदेवता प्रत्यधिदेवता सहिताय अङ्गारकाय नमः प्रवः शुक्राय भानवे भरद्वजम् हव्यम् मतिम् चाग्नये सुपोदम् यो देव्यानि मानुषा जनोगश्यम् दर्विश्वानि विद्मनाचिकाति इन्द्राणि मासुनारिषु सुपत्ने महवश्रवम् न ह्यस्या परम् जनजरसामरते पतिः इन्द्रम् व विश्वतस्परिह वामहे जनेभ्यः अस्माकमस्तु केवलः अधिदेवता प्रत्यधिदेवता सहिताय भगवते शुक्राय नमः आज्ञाय स्वसमेतु ते विश्वतः स्वमवृत्ययम् भवावाजस्य सङ्गते अत्सु मे सोमा अब्रवेदम् दर्विश्वानिपेषजा अग्निम् च विश्वसम्भव वामश्च विश्वभेरजेः गौरेमिमायसलिलानि तक्षत्येकपदेत्युपदे सा चतुष्पदे अष्टापदे नवपदे बभूविषे सहस्राग्जरामरमे व्योमन् अजिदेवता
प्रत्यति देवता सहिताय सोमाय नमः उद्भज्यस्ताग्ने प्रतिजागृज्येन मिट्टा भोर्त्रे सकंसते धामिजिम् च पुनक्रण्वज्ञस्त्वामिदमञ्जुमानमन्वादागुंसेत्तिगितन्तुमेताम् इदम् विष्णुर्विचक्रमे त्रेधानिदधे पदम् समानमस्य वागुम् सुरे विष्णा ननाटमसि विष्णा पृष्ठमसि विष्णास्य त्रे स्वविष्णाज्योरसि विष्णा द्रवमसि विष्णवमसि विष्णवे त्वा अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः बृहस्पते अधियतर्योर्हाद्युमद्विभादिकृतुमज्जनेश यद्येत यच्छमसत्त्वप्रजातदस्मासुद्रविनन्देहि चित्राम् इन्द्रमरुत्वरिहवाहि सोमय्यताशार्याते अभिभस्वतस्य तव प्रणेदे तपशोरसम् मन्नापि वासन्ति कवयस्तु यज्ञाः ब्रह्मयज्ञानम् रसमम् पुरस्तात्मदस्वरुजोवेणावः स बुद्धिया उपमास्य विट्टाः सदश्चयो निवसदश्च विवः हरिदेवता प्रत्यधिदेवता निहिताय बृहस्पतये नमः सन्ना देवीरभिट्टयाप भवन्तु वेदये संयोरविश्वमन्दुनः प्रजापतेन त्वदेताञ्जन्या विश्वा जातानि परिदापभूव यत्कामास्ते जुहुमस्तन्नास्तु वयज्ञस्यामपतयो येनाम् यमय्यमप्रस्तरमायशेलाञ्जुरभिपितृभिः संविधानः आत्मन्त्राज्ञविषस्तावहन्ते नारायणि हविषामादयस्व अधिदेवता प्रत्यधिदेवता सहिताय सनेश्चराय नमः तया नश्चित्राभवदूते सदामृतः सखा तया सजिष्टया मृता आयङ्गप्रज्ञरग्रभेदसनम् मातरम् पुनः वितरम् च प्रयान् सुवः यत्ते देवेन निरनिराभबन्धतामग्रेवास्त्वविधर्त्याम् इदम् वेदद्दिव्याम्यायुषा न मध्या तथा जीवपितुमद्धि प्रमुक्तः अधिदेवता प्रत्यधिदेवता सहिताय राहवे नमः केतम् कृण्वन्न केतवेश मर्या अपेशसे समुषद्भिरदायधाः ब्रह्मा देवानाम् पदवे कवेनाम् सर्वप्राणाम् महिषा मृगाणाम् सेनारुद्रानागस्वतुदर्वणा नागुम् सोमः पवित्रमत्येतिरेपन्ने सचित्रचित्रम् चिदयन्तमस्मे चित्रक्षत्रचित्रतमम् वयोधा चन्द्रम् रजम् पुरवीरम् बृहन्तम् चन्द्रचन्द्राभिर्गृणते युवस्व अधिदेवता प्रत्यधिदेवता सहिताय केतवे नमः अन्तरपुष्पम् ॐ योमाम् पुष्पम् वेदा पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् पशुवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति याग्नेरायतनम् वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनम् वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो पश्यतपत आयतनम् वेद आयतनवान् भवति आपो वा अपश्यतपद आयतनम् आयतनवान् भवति य एवम् वेद योप
ఆగతనం వేద ఆయతనవాన్ భవతి చంద్రబావ అపామాయతనం ఆయతనవాన్ భవతి యశ్చంద్రవస ఆయతనం వేద ఆయతనవాన్ భవతి పాపో వై చంద్రవస ఆయతనం ఆయతనవాన్ భవతి యయేవం వేద యో పాపాయతనం వేద ఆయతనవాన్ భవతి నక్షత్రాదివ అపామాయతనం ఆయతనవాన్ భవతి యో నక్షత్రానామాయతనం వేద ఆయతనవాన్ భవతి ఆవో వై నక్షత్రానామాయతనం ఆయతనవాన్ భవతి యయేవం వేద యో పాపాయతనం వేద ఆయతనవాన్ భవతి పర్జన్యో వా అపామాయతనం ఆయతనవాన్ భవతి యః పర్జన్యస్యాయతనం వేద ఆయతనవాన్ భవతి ఆవో వై పర్జన్యస్యాయతనం ఆయతనవాన్ భవతి యయేవం వేద యో పాపాయతనం వేద ఆయతనవాన్ భవతి సంవత్సరో వా అపామాయతనం ఆయతనవాన్ భవతి యత్సంవత్సరస్యాయతనం వేద ఆయతనవాన్ భవతి ఆపో వై సంవత్సరస్యాయతనం ఆయతనవాన్ భవతి యయేవం వేద యోత్సునాభం ప్రతిష్ఠితాం వేద ప్రత్యేవ తిష్ఠతి రాజాధిరాజాయ ప్రసయ్యసాయినే నవా వయం వై శ్రవణాయ కుర్మహే సభే కామాన్ కామకామాయ మహ్యం కామేశ్వరో వే శ్రవణో దదాతు కుభేరాయ వే శ్రవణాయ మహారాజాయ నమః ఓం తత్ బ్రహ్మా ఓం తత్ వాయుః ఓం తదాత్మా ఓం తత్ సత్యం ఓం తత్ సర్వం అంతశ్చరతి భూరేర్గుహాయాం విశ్వమూర్తిషు సంయజ్ఞస్త్వం వషట్కారస్త్వమింద్రస్త్వం రుద్రస్త్వం విష్ణుస్త్వం బ్రహ్మస్త్వం ప్రజాపతిః తందతామహాభోజ్యోతిరసామృతం బ్రహ్మభోర్భువః సువరో నిధనపతయే నమః నిధనపతాన్నిగాయ నమః ఊర్ధ్వాయ నమః ఊర్ధ్వలింగాయ నమః హిరణ్యాయ నమః హిరణ్యలింగాయ నమః సువర్ణాయ నమః సువర్ణలింగాయ నమః దివ్యాయ నమః దివ్యలింగాయ నమః భవాయ నమః భవలింగాయ నమః సర్వాయ నమః సర్వలింగాయ నమః శివాయ నమః శివలింగాయ నమః జ్వలాయ నమః జ్వలలింగాయ నమః ఆత్మాయ నమః ఆత్మలింగాయ నమః పరమాయ నమః పరమలింగాయ నమః స్థాపయతి పాని మంత్రం పవిత్రం సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ వై నమో నమః భవే భవేనాది భవే భవస్వమాం భవద్భవాయ నమః వామదేవాయ నమః జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కల వికరణాయ నమో బల వికరణాయ నమో బలాయ నమో బల ప్రమథనాయ నమః సర్వభూతదమనాయ నమః మనాన్మనాయ నమః అఘోరేభ్యో దఘోరేభ్యో ఘోరఘోరతరేభ్యః సర్వేభ్యః సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యః తత్పరుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్ ఈశాన సర్వవిద్యానామీశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్ బ్రహ్మణాధిపతిర్ బ్రహ్మా శివో మే అస్తు సదాశివ.
namo hiranyabahave hiranyavarnaya hiranyarupaya hiranyapadaye ambikapadaye umapadaye pasupadaye namo namaha nakarmana na prajaya dhane natyake naike amritattvamanasah parena nagannihitam guhayam bibhradaye dadyataya visande Vedanta vijjana sunajjitartha sanyasa yoga dhyadaya suddha sattvaha te brahma loke tu parandakale paramrita parivajjanti sarve dahram vipapam parame svabhodayat pundarekam paramadhya sakyastha tatra vidagram gahanam vidagastasmin Ya vedata svara prakta vedante ja pratishthita tasya prakatale rajya parasya maheswaraha Shvetarka Ganapati Mantram Om Om Namo Bhagavate Shvetarka Ganapataye Shvetarka Mola Nivasaya Vasudeva Priyaya Daksha Prajapati Rakshakaya Surya Varadaya Kupara Gurave Brahmati Sura Sura Panditaya Sarpa Bhutanaya Shashanga Shekaraya Sarpa Mala Lankrita Dehaya Dharma Dvajaya Dharma Vahanaya Trahi trahi, dehi dehi, avatara avatara, ganganapate, bakratunda ganapate, paravarada, sarva purusha vashankara, sarva dushta graha vashankara, sarva dushta mriga vashankara, sarva shva vashankara, vashiguru vashiguru, Sarva doshan bandhaya bandhaya Sarva vyadhin nikrantaya nikrantaya Sarva vidhani samhara samhara Sarva daridhyam mojaya mojaya Sarva vignan chindhi chindhi Sarva vajran spodaya spodaya Sarva shatrur chadaya chadaya Sarva samriddhin guru guru Sarva karyani sadhaya sadhaya Vam gam jim gom gaim gom ganganapataye ham vat svaha Ashirvada mantram Om Labhandeha putran labhandeha putran Sarvasyapte sarvasya jette sarvameva tena prati sarvam jayate Pradhyasmaham yennamaso vasadhyā Mitram devam mitrabheyam nostko Anuradhani havisha vardhayantaha Satanjireva saradasaviraha Nava nava bhavati jaya mananam Kedurthasame chagre Bhagam deve pyovitadhar Chayam prachandramas Tiradidir dhamayu Sumangali niyam vasori magum sameta pasyata Saubhagya vasi tattvaya dastham viparetana Himan Tamindrame Vasya Putragum Subhagangura Dasasya Putrana Dehi Padimega Dasangrithi Satamanam Bhavati Shataya Purusha Shatem Niya Ayushya Vendriye Pratitirtati Sir Vajya Sravayushya Varajya Vavidhaccha Bhavanam Mahiyate Dhanyam dhanam vasam bhagavatra labham satasam vatsaram devdhamayu Om Yagungar Gungar
yasini vali sini vali ya gungar gungar yasini vali yasini vali sini vali ya yasini vali ya yasini vali ya yasini vali ya sini vali ya yasini vali sini vali ya raka raka yasini vali sini vali ya raka ya raka raka ya ya raka ya ya raka ya ya raka ya raka ya ya raka raka ya saraswati saraswati ya raka raka ya saraswati ya saraswati saraswati ya ya saraswati saraswati di saraswati savita paschana savita purasta savito tarata savita dharata savita nasvati sarvada dim savitano rasadam dirghamayu om pradanya priprada agne adari praprada aryagne adaryagne agne taryadaryagne pradaram pradaram agne adaryadaryagne pradaram agne pradaram pradaram agne pradaranna pradaram agne pradaranna pradaranna pradaram pradaranna ayarayanna pradara pradaranna ayo pradaramide prataram ayarayanna ayo ayaratyayo sagambhasya labhaktishirindriyane angaanyatman visajatadashvina ātmānamaṅge samadhā sarasvati indasya rūpakam satamānamāyuh Om Budriya raudrena raudrena budriya budriya raudrena raudrena nikena nikena raudrena raudrena nikena anikena pahi bhagyanikena nikena pahi pahi ma ma pahi pahi ma magne agne ma magne agne vibrihi vibrihi agne agne vibrihi vibrihi ma ma vibrihi vibrihi ma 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 higam zer higam zer ma ma higam zihe higam zer higam zihe om poshada yasagam samoshada yavoshada yasam samvadande vadande sagam samvadande vadande so mena so mena vadande vadande so mena so mena sah sah so mena so mena sah saharagya ragya sah saharagya ragya diragya jaspay karati karati jaspay jaspay karati karati brahmana brahmana karati karati brahmana brahmanastandam brahmana brahmanastam tagam rajan rajan tandagam rajan rajan parajamasi parajamasi rajan rajan parajamasi parajamasi di